नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे अद्य अष्टादशाधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे व्येयसंवरणे इति धातुपर्यन्तं रूपाणि निगदितानि। ततः अग्रे अद्य हुवेय स्पर्धायां शब्दे च इति धातोः रूपाणि निगदितुं प्रयत्यते। हुवेय धातुः स्पर्धायाम् अर्थे वर्तते। स्पर्ध धातुः आदौ आगतः। स्पर्ध संघर्षे स्पर्धते। स्पर्धायाम् अर्थे अपि वर्तते, सहैव शब्दे अपि वर्तते। शब्दः अत्र आकारणरूपः शब्दविशेषो ग्राह्यः। संबोधनं नामोच्चारणपूर्वकं यः कश्चन आकार्यते, स्वसमीपं प्राप्यते, तदर्थं यत् आकारणं भवति, नामोच्चारणपूर्वकं संबोधनं भवति, तस्मिन् अर्थे अपि अयं धातुः वर्तते। आह्वयति अर्थात् आकारयति। हित्वात् उभयपदी वर्तते, परस्मैपदे अपि आत्मनेपदे अपि। किन्तु स्पर्धायाम् अर्थे आङ्पूर्वकः अयं धातुः नित्यम् आत्मनेपदी भवति। स्पर्धायामाङ्ः इति सूत्रमस्ति, येन स्पर्धायाम् अर्थे आङ्पूर्वकः हुवेय धातुः नित्यम् आत्मनेपदे विधीयते। उदाहरणम् अस्ति, कृष्णश्चाणूरम् आह्वयते। तत्र आह्वयति इति प्रयोगो न भवति। भवतु लटि लकारे रूपाणि उच्यन्ते। ह्वयति, ह्वयतः, ह्वयन्ति, ह्वयसि, ह्वयथः, ह्वयथ, ह्वयामि, ह्वयावः, ह्वयामः। आत्मनेपदे ह्वयते, ह्वयेते, ह्वयन्ते, ह्वयसे, ह्वयेथे, ह्वयध्वे, ह्वये, ह्वयावहे, ह्वयामहे। लिटि लकारे ह्वय धातुः लिटि, परस्मैपदे तिपि नलि, ह्वे इति एकारस्य आदे च उपदेशे शिति इति आत्वे वा अत्र द्वित्वं प्राप्तं। तिपि शिपि मिपि तु अकित्वात् वचि स्वपि यजादीनां किति इत्यनेन संप्रसारणं प्राप्तं न भवति। एकवचनेषु त्रिषु प्रत्ययेषु द्वित्वं भवति। द्वित्वानन्तरम् अभ्यासस्य संप्रसारणं जायते, लिट्यभ्यासस्योभयेषाम् इत्यनेन। तथैव अत्रापि द्वित्वं प्राप्तं, तद् द्वित्वं बाधित्वा संप्रसारणं विधीयते। द्वित्वात् प्रागेव। सूत्रमस्ति अभ्यस्तस्य च। अत्र सूत्रे तु पदद्वयमेव वर्तते। अभ्यस्तस्य इति षष्ठ्येकवचनान्तं, च इति अव्ययम्। अनुवृत्तिरस्ति कस्य? पूर्वसूत्रस्य। किमस्ति पूर्वसूत्रं? हुवः संप्रसारणं। तत्सूत्रम् अनुवृत्तं भवति। तेन अर्थो भवति अभ्यस्तस्य
वह संप्रसारणं भवति। वह अर्थात ह्वे धातुः कृतात्वस्य हुआ इत्यस्य षष्ठी एकवचने रूपं वर्तते हुआ इति। अत्र अभ्यस्तस्य इत्यस्य यथा श्रुतम् एव अर्थः क्रियते चेत् द्वित्वानन्तरम् अभ्यस्त संज्ञा भवति उभे अभ्यस्तम्। तर्हि द्वित्वानन्तरं यदि संप्रसारणं क्रियेत तदा तु उत्तरखण्डे संप्रसारणं स्यात्, अभ्यासे तु प्राप्तस्य संप्रसारणस्य न संप्रसारणे संप्रसारणम् इति निषेधो भवेत्। किन्तु तथा नेष्टं, द्वित्वात् प्रागेव संप्रसारणम् इष्टं, संप्रसारणानन्तरं पुनः प्रसंग विज्ञानात् सिद्धम् इति परिभाषया द्वित्वं विधातव्यं। कथं भविष्यति? तत्र अभ्यस्तस्य इति पदस्य व्याख्यानं विधेयः। अभ्यस्तम अर्थात अभ्यस्त संज्ञा अस्ति अस्य स अभ्यस्तः हर्षादित्वात् अच् प्रत्यये सति अच् प्रत्ययान्तः अभ्यस्त शब्दः। सः कः? अभ्यस्त संज्ञा निमित्तं सनादिः सन लिट् इत्यादयः प्रत्ययाः ये अभ्यस्त संज्ञायां निमित्तं वर्तन्ते परंपरया। सनं निमित्तीकृत्य लिटं वा निमित्तीकृत्य धातुर्द्वित्वं भवति, द्वित्वानन्तरम् अभ्यस्त संज्ञा भवति। अभ्यस्त संज्ञायां निमित्तं जातं सनादिः। तस्य अभ्यस्तस्य अर्थात सनादेः प्रत्ययस्य या प्रकृतिः हुएय धातु रूपा तस्य हुएयः संप्रसारणम् एवं अर्थो भवति। अभ्यस्त संज्ञा निमित्तं यः सनादिः प्रत्ययः तस्य प्रत्ययस्य प्रकृतिभूता या हुएय धातु रूपा तस्य धातुरूपस्य संप्रसारणं भवति। अर्थात यत्र यत्र हुएय धातोः द्वित्वं विधातव्यमस्ति भविष्यति काले अभ्यस्त संज्ञा कर्तव्या अस्ति तत्र तत्र द्वित्वात् प्रागेव धातोः पूर्वं संप्रसारणं विधातव्यम्। अत्र लिटि लकारे लिटि धातोरनभ्यासस्य इति द्वित्वं कर्तव्यमस्ति, द्वित्वानन्तरम् अभ्यस्त संज्ञा भविष्यति। अतः भाविनी अभ्यस्ते भाविन्याम् अभ्यस्त संज्ञायां पूर्वं द्वित्वं बाधित्वा संप्रसारणं भवति अनेन सूत्रेण। अभ्यस्तस्य च इति सूत्रेण द्वित्वात् प्रागेव संप्रसारणं कर्तव्यम्। अत एव सूत्रस्य वृत्तिः क्रियते अभ्यस्ति भविष्यतो हुएयः संप्रसारणं स्यात्। यस्य हुएयः अभ्यस्त संज्ञा भाविनी वर्तते तस्य हुएयः द्वित्वात् पूर्वमेव संप्रसारणं कर्तव्यम्। क्रियतां संप्रसारण विधिः। वा इत्यत्र यः यण् वकारः तस्य संप्रसारणं भवति उकारः। उकारात् परः यः आकारः तस्य संप्रसारणाच्च इति पूर्वरूपं भवति उकारः। एवं च संप्रसारणे पूर्वरूपे कृते किं धातुरूपं जातं? हु इति। तस्य हु इत्यस्य पुनः प्रसंग विज्ञानात् द्वित्वं कर्तव्यं। हु इत्यस्य द्वित्वे हु अ अभ्यासे हकारस्य कुहोश्चुः इति चुत्वे झकारे, झकारस्य अभ्यासे चर्च इति जस्त्वे जकारे जुहु इति धातुरूपं जायते। तत्र प्रत्यययोगेन रूपाणि साधनीयानि।
नली परे उकारस्य अचोयिनीति इति वृद्धिः औकारः औकारस्य आवादेशः एक वचने जुहाव इति रूपम्। द्विवचने जुहु अतुस् उकारस्य यणं बाधित्वा उवंग भवति अचिष्णु धातु ब्रुवं योरियं उमगौ जुहु बतुः। बहुवचने जुहु गुहु। मध्यम पुरुषैक वचने थलः इडागमे भारद्वाज नियमेन थलः इडागम विकल्पो भवति। अजन्तो धातुः वर्तते क्रादिनियमेन प्राप्तस्य इडागमस्य अचस्तास्वत्थल्यनितो नित्यम् इति निषेधो भवति। तदनन्तरं ऋडितो भारद्वाजस्य इति विकल्पो भवति। इडागम पक्षे जुहु इथ उकारस्य सार्वधातु उकार धातुकयोः इति गुणे ओकारे अवादेशे जुहवीथ। इडागमाभावे जुहोथ। अथुसि अप्रत्यये च परे उभंगादेशे जुहुवथु जुहुव। उत्तम पुरुषेण लि णित्वद्भाव पक्षे वृद्धिः औकारः आवादेशः जुहाव। णित्वा भाव पक्षे उकारस्य गुणः ओकारः तस्य आवादेशः जुहव। वमयोः क्रादिनियमेन इडागमे जुहु इत्यत्र उकारस्य उभंगादेशे जुहुविव जुहुविम। एवं प्रकारेण लिटि रूपाणि भवन्ति परस्मैपदे जुहाव जुहुवतुः जुहुवुः जुहविथ जुहोथ जुहुवथुः जुहुव जुहाव जुहव जुहुविव जुहुविम। यं प्रव्रजन्तमनुपेतमपेत कृत्यं द्वैपायनो विरह कातर आजुहाव। आंग पूर्वकस्य प्रयोगः अस्यैव आकारणे अर्थे वर्तते हे पुत्र इति आजुहाव आकारयामास। आत्मनेपदे जुहुवे जुहुबाते जुहुवीरे जुहुविषे जुहुबाते जुहुविड्वे जुहुविद्वे जुहुवे जुहुविमहे जुहुविमहे। एवं प्रकारेण द्वयोः पदयोः लिटि लकारे रूपाणि उक्तानि। तदत्र ग्रन्थे लिखितं ततो द्वित्वं सम्प्रसारणानन्तरं द्वित्वं भवति। रूपाणि जुहाव जुहुवतुः जुहुवुः। परस्मैपदे प्रथम पुरुषे त्रिषु वचनेषु जुहविथ जुहोथ मध्यम पुरुषैक वचने जुहुवे आत्मनेपदे प्रथम पुरुषैक वचने। अग्रे आर्धातुकेषु लकारेषु धातोः एचः एकारस्य आत्वे कृते ह्वा इत्यस्य रूपं भवति। अनिट् धातुः वर्तते अतः लिटि लकारे तासः इडागम निषेधे रूपाणि भवन्ति। परस्मैपदे ह्वाता ह्वातारौ ह्वातारः ह्वातासि ह्वातास्तः ह्वातास्थः ह्वातास्मि ह्वातास्वः ह्वातास्मः। आत्मनेपदे ह्वाता ह्वातारौ ह्वातारः ह्वातासे ह्वातासाथे ह्वाताद्वे ह्वाताहे ह्वातास्महे ह्वातास्महे। नृटि लकारे परस्मैपदे ह्वास्यति ह्वास्यता ह्वास्यन्ति ह्वास्यसि ह्वास्यथा ह्वास्यत ह्वास्यामि ह्वास्याव ह्वास्यामः। आत्मनेपदे ह्वास्यते ह्वास्येते ह्वास्यन्ते ह्वास्यसे ह्वास्येते ह्वास्यद्वे ह्वास्ये ह्वास्यावहे ह्वास्यामहे। लोटि परस्मैपदे ह्वयतु ह्वयतात् ह्वयतां ह्वयन्तु ह्वय ह्वयतात् ह्वयतं ह्वयत ह्वयानि ह्वयाव ह्वयाम। आत्मनेपदे ह्वयतां ह्वयेतां ह्वयन्तां ह्वयस्व ह्वयेथां ह्वयध्वं ह्वयै ह्वयावहै ह्वयामहै। लङि परस्मैपदे अह्वयत् अह्वयताम् अह्वयन् अह्वयः अह्वयतम् अह्वयत अह्वयम् अह्वयाव अह्वयाम। आत्मनेपदे अह्वयत अह्वयेताम् अह्वयन्त अह्वयथाः अह्वयेताम् अह्वयध्वम् अह्वये अह्वयावहि
अह्वयामहि। विधिलिंगी परस्मैपदे ह्वयेत् ह्वयेतां ह्वयेयुः ह्वयेः ह्वयेतं ह्वयेत ह्वयेयं ह्वयेव ह्वयेम। आत्मनेपदे ह्वयेत ह्वयेयातां ह्वयेरन् ह्वयेथाः ह्वयेयाथां ह्वयेध्वं ह्वयेव ह्वयेय ह्वयेवहि ह्वयेमहि। आशीर्लिंगी आशीर्लिंगी परस्मैपदे यासुटः कित्वात् तत्र संप्रसारणं भवति। वचि स्वप्य जादीनां किति इति तत्र अभ्यस्तस्य च इति सूत्रं न प्रवर्तते। कुतः? तत्र अभ्यस्ति भविष्यन्नास्ति ह्वय धातुः, द्वित्वस्य प्रसंगो नास्ति। कित्वात् वचिस्वपि यजादीनां किति इत्यनेन संप्रसारणं। वा इत्यत्र वकारस्य उकारः आकारस्य संप्रसारणाच्च इति पूर्वरूपे हु इति रूपं जातं। तस्य यासुटि परे दीर्घो भवति। अकृत् सार्वधातुकयोर् दीर्घः रूपाणि भवन्ति परस्मैपदे। हूयात् हूयास्तां हूयासु हूयाः हूयास्तं हूयास्त हूयासं हूयास्व हूयास्म। आत्मनेपदे ह्वासिष्ठ ह्वासियास्तां ह्वासिरन् ह्वासिष्ठाः ह्वासियास्तां ह्वासिध्वं ह्वासिय ह्वासिवहि ह्वासिमहि। अग्रे लुङि लकारे वे धातु लुङि लकारे अडागमे परस्मैपदे प्रथम पुरुषैक वचने तिपि प्रत्यये चिलि लुङि इति चिलौ चिलेः स्थाने चिलेः सिच् इति सिजादेशे प्राप्ते। तम सिजादेशं बाधित्वा अत्र चिलेः स्थाने अङादेशो भवति। स च परस्मैपदे नित्यं भवति आत्मनेपदे विकल्पेन भवति। तेन त्रिविधानि रूपाणि भवन्ति। सूत्रमस्ति लिपि सिचि हुवश्च। लिपि धातोः सिचि धातुः लिप्पकारान्त सिच्चकारान्त लिप उपदेः उपदेहो वृद्धिः तुदागौ आगमिष्यति। लिम्पति लिम्पतीव तमोङ्गानि मृच्छकटिके प्रयोग। शिच धातुः अपि तत्रैव वर्तते तुदादौ एव। सिञ्चति क्षेमुचादीनाम् इति नुमागमो भवति लिपेरपि सिचेरपि। तेन सिञ्चति इति रूपं भवति सिच धातोः। एतयोर्धातवोः लुङि लकारे चिलेः स्थाने अङादेशो भवति। तथैव वः अपि वा धातोः वे स्पर्धायाम् इति धातोः कृतात्वस्य वा इत्यस्य लुङि लकारे चिलेः स्थाने अङादेशो भवति। लिपि सिचि हुवश्च इत्यनेन नित्यं भवति। आत्मनेपदे तो अस्य नित्यप्राप्तस्य विकल्पो विधीयते आत्मनेपदेष्वन्यतरस्याम्। लिपि सिचि हुवश्च इत्यस्य अर्थः अस्ति एभ्यश्च्लेरङ् स्यात्। एभ्यः लिपि सिचि वा इति त्रिभ्यः धातुभ्यः चलेः चलेः सिच् इति सूत्रात् चलेः इति पदम् अनुवृत्तम् अङ् स्यात्। अस्यति वक्ति ख्यातिभ्योङ् इति सूत्रात् अङ् इति पदम् अनुवृत्तम्। चलेः स्थाने अङ्गादेशो भवति। आत्मनेपदेषु विकल्पेन भवति। अन्यतरस्यां विकल्पेन भवति। तर्हि परस्मैपदे चलेः स्थाने नित्यम् अङ्गादेशः भवति। अङ्गादेशे कृते किं रूपं जातम्? अ हुआ अ ति। तेः इकारलोपे अ हुआ अ त। हुआ धातोः आकारस्य लोपो भवति। आतो लोप इति च। ङित् वर्तते अजादिः वर्तते आर्धातुकं वर्तते। अजाद्योः आर्धातुकयोः किङिदितोः परतः
आतो लोपः स्यात् इति अर्थः कृतः। अङि प्रत्यय आकारलोपे परस्मैपदे रूपाणि भवन्ति अहुवत् अहुवताम् अहुवन् अहुवः अहुवतम् अहुवत अहुवम् अहुवाव अहुवाम। आत्मनेपदे विकल्पेन भवति अङादेशः। अङादेशपक्षे रूपाणि भवन्ति तत्रापि अङि परे आकारलोपः अहुवत अहुवेताम् अहुवन्त अहुवथाः अहुवेथाम् अहुवध्वम् अहुवे अहुवावहि अहुवामहे। आत्मनेपदे अङादेशाभाव पक्षे चलेः स्थाने सृजादेशो भवति। सृजादेशपक्षे रूपाणि भवन्ति। स्विचः इडागम निषेधो भवति धातोः अनिट्कत्वात् एकाच उपदेशेनुदात्तात् इत्यनेन तेन रूपाणि भवन्ति अहुवास्त अहुवासाताम् अहुवासत अहुवास्थाः अहुवासाथाम् अहुवाध्वम् अहुवासि अहुवास्महि अहुवास्महि। एवं प्रकारेण त्रिविधानि रूपाणि जातानि लुङि लकारे। अग्रे लृङि परस्मैपदे अहुवास्यत् अहुवास्यताम् अहुवास्यन् अहुवास्यत् अहुवास्यः अहुवास्यतम् अहुवास्यत अहुवास्यम् अहुवास्याव अहुवास्याम। आत्मनेपदे अहुवास्यत अहुवास्येताम् अहुवास्यन्त अहुवास्यथाः अहुवास्येथाम् अहुवास्यध्वम् अहुवास्ये अहुवास्यावहि अहुवास्यामहि। एवं प्रकारेण वयं स्पर्धायाम् इति धातोः सर्वेषु लकारेषु उभयोरपि पदयोः सर्वाणि रूपाणि निगदितानि भवतु। किम् अत्रैव पाठविरामो विधातव्यः भवतु। पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।